मम पाठ्यांशः माघकाव्यं। माघकाव्यविषये अहम् अत्र प्रथमस्य श्लोकस्य प्रथमं पाठं वदामि। श्रियः पतिः श्रीमतिशासितुं जगत् जगन्निवासो वसुदेवसद्मनि वसन् ददर्शावतरन्तमम्बरात् हिरण्यगर्भाङ्गभुवं मुनिं हरिः। श्रियः पतिः श्रीमतिशासितुं जगत् जगन्निवासो वसुदेवसद्मनि वसन् ददर्शावतरन्तमम्बरात् हिरण्यगर्भाङ्गभुवं मुनिं हरिः। मिलित्वा पादद्वयं पठामः, मेलयित्वा पादद्वयं पठामः। श्रियः पतिः श्रीमतिशासितुं जगज्जगन्निवासो वसुदेवसद्मनि वसन् ददर्शावतरन्तमम्बराद्धिरण्यगर्भाङ्गभुवं मुनिं हरिः। श्रियः पतिः श्रीमतिशासितुं जगज्जगन्निवासो वसुदेवसद्मनि वसन् ददर्शावतरन्तमम्बराद्धिरण्यगर्भाङ्गभुवं मुनिं हरिः। पदविभागं कुर्मः। श्रियः पतिः श्रीमति शासितुं जगत् जगन्निवासः वसुदेवसद्मनि वसन् ददर्श अवतरन्तम् अम्बरात् हिरण्यगर्भाङ्गभुवं मुनिं हरिः। पुनरेकवारं पदविभागं कुर्मः। तत्र समासपदानि अपि वयं जानीमः। श्रियः पतिः श्रीमति श्रीमति एकमेव एकमेव पदं। शासितुं जगत् जगन्निवासः जगत् निवासः जगन्निवासः एकं पदं समासपदं। वसुदेवसद्मनि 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 एकं पदं। वसन् ददर्श ददर्श क्रियापदम्। अवतरन्तम् अव इति उपसर्गपूर्वक शत्रन्त तृधातुरूपम्। अवतरन्तम् अम्बरात् अम्बराद् इत्यपि विभागः कर्तुं शक्यते। हिरण्यगर्भाङ्गभुवं हिरण्यगर्भ अंगभुवम् एकमेव पदं हिरण्यगर्भाङ्गभुवं मुनिं हरिः। पदविभागानन्तरं मम उद्देशेन पदार्थचिन्तनं कुर्मः। तदनन्तरम् अन्वयचिन्तनं कुर्मः। श्रियः पतिः श्रीः लक्ष्मीः। श्रियः नाम लक्ष्म्याः, लक्ष्म्याः पतिः।
श्रियः पतिः इति अनयोः द्वयोः पदयोः सम्बन्धः अस्ति। लक्ष्म्याः पतिः लक्ष्मीपतिः विष्णुः कृष्णः इति वक्तुं शक्यते। श्रीमती श्रीमती इति सप्तमी विभक्त्यन्तं पदं। श्रीः अस्य अस्ति। यत्र श्रीः भवति तत् श्रीमत् भवति। श्रीः नाम लक्ष्मीः। लक्ष्मीः यत्र निवसति तत् स्थानं श्रीमत् इति भवति। श्रीमती इति सप्तमी विभक्ति एकवचन रूपम। शासितुं शासितुम् इत्युक्ते शासनं कर्तुम् इत्यर्थः। परिपालयितुम् इति भावः। शासितुं परिपालयितुम्। अतः किं परिपालयितुम् इति प्रश्नः भवति। तत्र जगत् जगत् शासितुम् इति अनयोः सम्बन्धः भवति। जगत् नाम लोकं। जगत् इति द्वितीया एकवचन रूपम। जगत् लोकं। जगत् लोकः। जगत् शासितुं लोकं रक्षितुम् इति तयोः सम्बन्धः। शासितुं जगत् इत्युक्ते जगत् शासितुं लोकं रक्षितुम्। जगन्निवासः जगन्निवासः श्रियःपतिरेव जगन्निवासः। जगत् निवासः यस्य सः जगन्निवासः। जगति सर्वत्रापि भगवान निवसति। सर्वत्र जगति जगन्निवासः इत्युक्ते जगति सर्वत्रापि निवासः यस्य भवति सः जगन्निवासः। अत्र जगन्निवासः इत्युक्ते जगतां निवासः इत्यपि वक्तुं शक्यते। जगतां निवासः जगदाधारः इत्यर्थः। जगतां लोकानां सर्वेषामपि आधारभूतः। सर्वत्र जगति वर्तते भगवान्। एवं जगतां सर्वेषां निवासभूतोऽपि भगवान्। इति उभयथापि वयम् अर्थं वक्तुं शक्नुमः। किन्तु अत्र विशेषेण जगतां निवासः जगदाधारः इति अर्थं वयं स्वीकुर्मः तर्हि उत्तमं भवति। वसुदेव सद्मनि वसुदेवस्य सद्म। वसुदेवस्य सद्म सद्म नाम गृहं। वसुदेवस्य गृहे वसुदेव सद्मनि वसन्।
वसुदेवसद्मनि वसुदेवस्य गृहे पूर्वं श्रीमती वसुदेवसद्मनि इति श्रीमती इति पूर्वपदेन सह वसुदेवसद्मनि इति पदस्य सम्बन्धः अस्ति। सद्मनि इति सप्तमी विभक्ति एकवचनं, श्रीमती इत्यपि सप्तमी विभक्ति एकवचनं। श्रीमती वसुदेवसद्मनि इति अनयोः पदयोः सम्बन्धः। वसुदेवसद्मनि इति समासपदस्य श्रीमती इति पदेन सह सम्बन्धः। तथा च तयोः द्वयोः अपि सम्बन्धः अस्ति इति चिन्तनं करणीयम्। श्रीमती वसुदेवसद्मनि। अनन्तरं द्वितीयभागे वसन् वसन् वसति इति वसन्। यः वसति सः वसन्। कः वसति? वसुदेवसद्मनि कः वसति? यः वसति सः वसन्। हरिः कः? हरिः इति श्लोकस्य अन्ते एकं पदं वर्तते, वसन् हरिः। एतावता अत्र अस्माभिः चिन्तनं करणीयं। श्रियः पतिः श्रीमती वसुदेवसद्मनि वसन् हरिः इति इत्येतेषां परस्परं सम्बन्धः अस्ति। यः वसति सः वसन् सः हरिः। श्रियः पतिः वसन् हरिः। जगन्निवासः इत्यपि। श्रियः पतिः जगन्निवासः कुत्र प्रथमा विभक्तिः अस्ति इति चिन्तनं करणीयं। श्रियः पतिः प्रथमा विभक्तिरस्ति। जगन्निवासः इत्यत्र प्रथमा विभक्तिरस्ति। वसन् इत्यत्र प्रथमा विभक्तिः अस्ति। हरिः इत्यत्र प्रथमा विभक्तिः अस्ति। तथा च श्रियः पतिः जगन्निवासः श्रीमती वसुदेवसद्मनि वसन् हरिः इति एक भावः अस्माकं मनसि आगतः। वसुदेवसद्मनि वसति कृष्णः। किमर्थं वसति? जगत् शासितुं। जगत् शासितुं श्रीमती वसुदेवसद्मनि वसन् श्रियः पतिः जगन्निवासः हरिः इति परस्परं सर्वेषां शब्दानां सम्बन्धः अस्माभिः अवगतः। ददर्श। ददर्श इत्युक्ते क्रियापदं दृष्टवान् इत्यर्थः। अपश्यत्। पश्यति वर्तमानकाले, ददर्श भूतकाले लिटि। लिट् भूतकालं सूचयति। तथा च ददर्श अपश्यत्। कः अपश्यत्? हरिः अपश्यत्। कः हरिः? वसन् हरिः। कुत्र वसन् हरिः? श्रीमती वसुदेवसद्मनि वसन् हरिः। सः हरिः किमर्थं श्रीमती वसुदेवसद्मनि वसन् अस्ति? जगत् शासितुं। तथा च श्रियः पतिः जगन्निवासः जगत् शासितुं श्रीमती वसुदेवसद्मनि वसन्
हरिः ददर्श। किं ददर्श? मुनिं ददर्श। कः मुनिः? हिरण्यगर्भाङ्गभुवं मुनिं। द्वितीया विभक्तिः अस्ति। मुनिं हिरण्यगर्भाङ्गभुवम् अम्बरात् अवतरन्तम्। अवतरन्तम् अवतरन्तम् अम्बरात् अवतरन्तम्। अवतरन् अस्ति, मुनिः अवतरन् अस्ति। कस्मात् अवतरन् अस्ति? अम्बरात् अवतरन् अस्ति। अम्बरं नाम किम्? आकाशम्। आकाशं मार्गः, देवतानां विशेषेण मार्गः। अतः मार्गे मार्गात् अवतरन्तम्। उन्नत स्थानात् अधः स्थानम् अवतरति। ऊर्ध्वस्थाने स्थितः शनैः अधः आगच्छति, इतोपि अधः आगच्छति। एवं तथा अवतरन् अस्ति मुनिः। तं मुनिं ददर्श। अम्बरात् अवतरन्तं मुनिं ददर्श। कः सः मुनिः? हिरण्यगर्भाङ्गभूः। हिरण्यगर्भः इत्युक्ते ब्रह्मा। हिरण्मयं हिरण्यं हिरण्मयं जगत् सर्वं ब्रह्माण्डं सर्वं गर्भे यस्य वर्तते सः हिरण्यगर्भः। हिरण्यं गर्भे यस्य वर्तते सः हिरण्यगर्भः। हिरण्यम् इत्युक्ते सुवर्णं। सुवर्णम् इत्युक्ते सुवर्णसदृशं विश्वं सर्वं ब्रह्माण्डं सर्वं यस्य गर्भे वर्तते सः हिरण्यगर्भः। सः ब्रह्मा। हिरण्यगर्भः ब्रह्मा। ब्रह्माण्डं सर्वं स्व उदरे धारयति। तदनन्तरं सृष्टिकाले सः सृजति। अतः हिरण्यगर्भः ब्रह्मा। हिरण्यगर्भस्य अङ्गभूः। तस्य अङ्गं मनः। मनः अपि अङ्गं, शरीर अवयवाः अपि अङ्गानि। मनः इन्द्रियाणि शरीर अवयवाः शरीरं च सर्वं मिलित्वा अङ्गी भवति। तत्र हिरण्यगर्भस्य अङ्गं शरीरं। तत्र मनोरूपभागात् ब्रह्ममानसपुत्राः जायन्ते। भागवते उत्संगात् नारदो जज्ञे इति। उत्संगः इत्युक्ते ऊरुभागः। यत्र उपवेशनं भवति सः उत्संगः। उत्संगात् नारदः उत्पन्नः। तथा च हिरण्यगर्भस्य ब्रह्मणः उत्संगरूपात् अंगात् उत्पन्नः भवतीति भूः। उत्पन्नः नारदः। नारदः मुनिः। ब्रह्ममानस संजातः इत्यपि नारदस्य कुत्रचित् वर्णनं वर्तते। तथा च हिरण्यगर्भाङ्गं नाम मनः, ब्रह्ममनः, अथवा हिरण्यगर्भाङ्गं नाम ब्रह्मणः ऊर्भागः। तस्मात् जातः एषः नारदः मुनिः। तथा च हिरण्यगर्भाङ्गभुवं मुनिं
ददर्श हिरण्यगर्भांगभुवं मुनिं ददर्श श्रियः पतिः श्रीमति शासितुं जगत् जगन्निवासो वसुदेवसद्मनि वसन् ददर्शावतरन्तमम्बरात् हिरण्यगर्भांगभुवं मुनिं हरिः। एतस्य विवरणम् अन्य पाठेपि वयं कुर्मः।